ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। धन्वन्तरये अमृतकलशहस्ताय। ॐ नमो भगवते वासुदेवाय। धन्वन्तरये अमृतकलशहस्ताय। सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। श्रीमहाविष्णवे नमः। ॐ नमो भगवते वासुदेवाय। धन्वन्तरये अमृतकलशहस्ताय। ॐ नमो भगवते वासुदेवाय। धन्वन्तरये अमृतकलशहस्ताय। सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। श्रीमहाविष्णवे नमः। ॐ नमो भगवते वासुदेवाय। धन्वन्तरये अमृतकलशहस्ताय। ॐ नमो भगवते वासुदेवाय। धन्वन्तरये अमृतकलशहस्ताय। सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। श्रीमहाविष्णवे नमः। ॐ नमो भगवते वासुदेवाय। धन्वन्तरये अमृतकलशहस्ताय। ॐ नमो भगवते वासुदेवाय। धन्वन्तरये अमृतकलशहस्ताय। सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। श्रीमहाविष्णवे नमः। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं मोक्षदं तं नमाम्यहम्। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगिता अजाक्पटुत्वं च अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। श्रीहनुमते नमः। श्रीहनुमते नमः। श्रीहनुमते नमः। क्रीं अच्युत अनन्त गोविन्द विष्णु नारायणामृत। क्रीं अच्युत अनन्त गोविन्द विष्णु नारायणामृत। क्रीं अच्युत अनन्त गोविन्द विष्णु नारायणामृत। रोगान्मे नाशयाशेषान् आसु धन्वन्तरे हरे। रोगान्मे नाशयाशेषान् आसु धन्वन्तरे हरे।
आरोग्यं दीर्घमायुष्यं बलं तेजो धियं श्रियम् आरोग्यं दीर्घमायुष्यं बलं तेजो धियं श्रियम् स्वभक्तेभ्यः अनुगृह्णन्तं वन्दे धन्वन्तरिं हरिम् स्वभक्तेभ्यः अनुगृह्णन्तं वन्दे धन्वन्तरिं हरिम् धन्वन्तरेरिमं श्लोकं भक्त्या नित्यं पठन्ति ये अनारोग्यं न तेषां स्यात् सुखं जीवन्ति ते चिरम् धन्वन्तरेरिमं श्लोकं भक्त्या नित्यं पठन्ति ये अनारोग्यं न तेषां स्यात् सुखं जीवन्ति ते चिरम् ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय वज्रजलौकहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय वज्रजलौकहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ वासुदेवाय विद्महे सुधाहस्ताय धीमहि तन्नो धन्वन्तरिः प्रचोदयात्। ॐ वासुदेवाय विद्महे सुधाहस्ताय धीमहि तन्नो धन्वन्तरिः प्रचोदयात्। नवग्रह प्रार्थना आरोग्यं पद्मबन्धुः वितरतु नितरां सम्पदं सीतरश्मिः भूलाभं भूमिपुत्रः सकलगुणयुतां वाग्विभूतिं च सौम्यः सौभाग्यं देवमन्त्री रिपुभयशमनं भार्गवः शौर्यमार्किः दीर्घायुः सैंहिकेयः दीर्घायुः सैंहिकेयः विपुलतरयशः केतुराचन्द्रतारम् अरिष्टानि प्रणश्यन्तु दुरितानि भयानि च शान्तिरस्तु शुभं मेस्तु ग्रहाः कुर्वन्तु मङ्गलम् अरिष्टानि प्रणश्यन्तु दुरितानि भयानि च शान्तिरस्तु शुभं मेस्तु ग्रहाः कुर्वन्तु मङ्गलम्। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवनारायण नमोऽस्तु ते। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि लक्ष्मीनारायणायेति समर्पयामि लक्ष्मीनारायणायेति समर्पयामि। श्रियः कान्ताय कल्याणनिधये निधयेऽर्धिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। श्रियः कान्ताय कल्याणनिधये निधयेऽर्धिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। श्रियः कान्ताय कल्याणनिधये निधयेऽर्धिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। श्रीनिवासाय मङ्गलम् श्रीनिवासाय मङ्गलम्।